दिव्य शिवाय सतम नमः नमः प्रगते भद्राय प्रथा सप्तामः सोमो राजा विद्वान् यक्षमादमुच्यत द्वितीयं ब्रह्मचारिणी तृतीयं चंद्रघंटेति कुष्मांडेति चतुर्थकं पंचमं स्कंदमातेति षष्ठं कात्यायनीति सप्तमं कालरात्रीति महागौरीति चाष्टमं नवमं सिद्धिदात्री च नवदुर्गा प्रकीर्तिताः नमः। मांगल्ये शिवे सर्वार्थ साधिके शरण्ये त्र्यंबके गौरी नारायणी नमोस्तुते। गतदीनाथ परित्राण परायणे सर्वस्यापि हरे देवी नारायणी नमोस्तुते। सर्वस्वरूपे सर्वेशे सर्वशक्ति समन्विते भरविस्त्राय नो देवी दुर्गे देवी नमोस्तुते। शेषान अपहंसि तुष्टारुष्टात् कामान् सकलान् अभीष्टान् त्वामाशितानां विपन्नरानां त्वामाशिताय शैतान् प्रयान्ति प्रशमनं त्रैलोक्यसखिलेश्वरी एवमेव त्वया कार्यम् अस्मद्वैरिविनाशनम्। धनधान्यसुतानुतामृशोमत्प्रसादेन भविष्यति न संचयः। मङ्गलाकाली भद्रकाली कपालिनी दुर्गा क्षमा शिवादात्री स्वाहा सदा नमोस्तुते। सौभाग्यम् आरोग्यम् देहि मे परमं सुखम् रूपं देहि जयं देहि जशो देहि दुशो देहि रूपं देहि जयं देहि जशो देहि दुशो देहि। विशक्तिनन्त वीर्या विश्वस्य बीजं परमासि माया सम्मोहितं देवि समस्तमेतत् त्वं वै प्रसन्ना भुवि मुक्तिहेतुः। शान्ति शान्ति शान्ति। संस्थिता नमस्तस्यै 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 नमो नमः। देवि सर्वभूतेषु रूपेण संस्थिता नमस्तस्यै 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 नमो नमः। भूतेषु रूपेण संस्थिता नमस्तस्यै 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 नमो नमः। नमस्तस्यै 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 नमो नमः। भूतेषु रूपेण संस्थिता नमस्तस्यै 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 नमो नमः। वेन संस्थिता नमस्तस्यै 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 नमो नमः। अन्तर्कितानि च तानि सर्वाणि प्रदक्षिणन्तु प्रदक्षिणा पदे पदे। प्रचरन्ति श्रीकाहस्तानि खङ्गिनः ते खागुं सहस्रयोजने भदन्वानि तन्मसि। Thank you.